सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्री गुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ पञ्चदशोऽध्यायः। श्रीशुक उवाच ततश्च पौगण्डवयश्रुतौ रजे बभूवतुस्तौ पशुपालसम्मतौ काश्चारयन्तौ सखिभिः समं पदैः बृन्दावनं पुण्यमतीव चक्रतुः तन्माधवो वेणुमुदीरयन् वृतो गोपैर्गृणद्भिः स्वयशोबलान्वितः पशून् पुरस्कृत्य पशव्यमाविशद् विहर्तु कामः कुसुमाकरं वनं तन्मञ्जुघोषालिमृगद्विजाकुलं मगन्मनः प्रत्यपयः सरस्वता वातेन जुष्टं शतपत्रगन्धिना निरीक्ष्यरन्तुं भगवान् मनोदधे स तत्र तत्रारुणपल्लवश्रिया फलप्रसूनोरुभरेण पादयोः स्पृशच्चिकान् वीक्ष्य वनस्पतिन्मुदा स्मयन्निवाहाग्रजमादिपूरुषः। श्री भगवान् उवाच अहो अमी देववरामरार्चितं पादाम्बुजं ते सुमनः फलार्हणं नमन्त्युपाधाय शिखाभिरात्मनः तमोपहत्यैतरुजन्म यत्कृतं ये ते लीनस्तव यशो अखिललोकतीर्थं गायन्तादिपुरुषानुपदं भजन्ते प्रायो अमी मुनिगणा भवदीयमुख्या गूढं वनेऽपि न जगत्यनघात्मदैवं नृत्यन्त्यमीशिकिन ईढ्यमुदाहरिण्यः कुर्वन्ति गोप्य इव ते प्रियं ईक्षणेन सूक्तैश्च कोकिलगणा गृहमागताय धन्यावनौकसय्यान्यि सतां निसर्गः धन्येयमद्य धरणी तृणवीरुदस्वत् पादस्पृशो द्रुमलताः करजाभिमृष्टाः नद्योद्रयः खगमृगा सदयावलोकैः गोप्योऽन्तरेण भुजयोरपि यत्स्पृहा श्रीः। श्रीशुक उवाच एवं वृन्दावनं श्रीमत् कृष्णः प्रीतमना पशून् रेमे सञ्चारयन्नद्रेः सरिद्रोधस्सु सानुगः क्वचिद् गायति गायत्सु मदान्धालिष्वनुव्रतैः उपगीयमानचरितः स्रग्वी सङ्कर्षणान्वितः क्वचिच्च कलहंसानामनुकूजति कूजितम् अभिनृत्यति नृत्यन्तं बर्हिणं हासयन् क्वचित् मेघगम्भीरया वाचा नामभिर्दूरगान् पशून् क्वचिदाह्वयति प्रीत्या गोपालमनोज्ञया चकोरक्रौञ्च चक्राह्व भारद्वाजांश्च बर्हिणः अनुरौति स्म सत्त्वानां भीतवद्व्याघ्रसिंहयोः क्वचित् क्रीडा परिश्रान्तं गोभोत्सङ्गोपबर्हणं स्वयं विश्रमयत्यार्यं पादसंवाहनादिभिः नृत्यतो गायतः क्वापि वल्गतो युध्यतो मितः गृहीतहस्तौ गोपालान् हसन्तौ प्रशंसतुः क्वचित् पल्लवतल्पेषु नियुद्धश्रमकर्षितः वृक्षमूलाश्रयश्येति गोपोत्सङ्गोपबर्हणः पादसंवाहनं चक्रुः केचित्तस्य महात्मनः अपरे हतपाप्मानो व्यजनैः समवीजयन् अन्ये तदनुरूपाणि मनोज्ञानि महात्मनः गायन्ति स्म महाराज स्नेहक्लिन्नधिया शनैः एवं निगूढात्मगतिस्वमाययां गोपात्मजत्वं चरितैर्विडम्बयन्।
रेमे रमालालितपादपल्लवो ग्राम्यैः समं ग्राम्यवदीशचेष्टितः श्रीदामा नाम गोपालो रामकेशवयोः सखा सुबलस्तोककृष्णाध्या गोपाः प्रेम्णीदमब्रुवन् राम राम महाबाहो कृष्णदुष्टनिबर्हन इतो विधूरे सुमहद् वनं तालालिसङ्कुलं फलानि तत्र भूरीनि पतन्ति पतितानि च सन्ति किं त्ववरुद्धानि धेनुकेन दुरात्मना सोऽतिवीर्यो असुरो राम हे कृष्ण कररूपदृक् आत्मतुल्यबलैरन्यैः ज्ञातिभिर्बहुभिर्वृतः तस्मात् कृतनराहाराद् भीतैर्नृभिरमित्रहन् न सेव्यते पशुगणैः पक्षिसङ्गैर्विवर्जितं विद्यन्ते अभुक्तपूर्वाणि फलानि सुरभीनि च एष वै सुरभिर्गन्धो विशुचिनोऽवगृह्यते प्रयच्छतानि नः कृष्ण गन्धलोभितचेतसां वाञ्छास्ति महती राम गम्यतां यदि रोचते एवं सुहृद्वच श्रुत्वा सुहृत्प्रियचिकीर्षयां प्रहस्य जग्मतुर्गोपैः वृतौ तालवनं प्रभु बलः प्रविश्य बाहुभ्यां तालान् सम्परिकम्पयन् फलानि पातयामास मतङ्गजैवौजसा फलानां पततां शब्दं निशम्यासुररासभः अभ्यधावत् क्षितितलं सनगं परिकम्पयन् समेत्य तरसा प्रत्यग्रे द्वाभ्यां पद्भ्यां बलं बलि निहत्यो रसिका शब्दं मुञ्झन् पर्यसरत्कलः पुनरासाद्य संरब्ध उपक्रोष्टापराक् स्थितः चरणावपरौ राजन् बलाय प्राक्षिपदृशा सतं गृहीत्वा प्रपदोः भ्रामयित्वैकपाणिना चिक्षेपदृणराजाग्रे ब्राह्मणत्यक्तजीवितं तेनाहतो महातालो वेपमानो बृहच्चिराः पार्श्वस्थं कम्पयन् भग्नः स चान्यं सोऽपि चापरं बलस्य लीलयोत्सृष्ट करदेहहताः तालाश्च कम्पिरे सर्वे महावातेरिता इव नैतच्चित्रं भगवति यनन्ते जगदीश्वरे ओतप्रोतमिदं यस्मिन् तन्तोष्वङ्गयता पटः ततः कृष्णं च रामं च ज्ञातयो धेनुकस्य ये क्रोष्टारोऽभ्यद्रवन् सर्वे संरब्धा हतबान्धवाः तान् स्थानापततः कृष्णो रामश्च नृपलीलया गृहीतपश्चाच्चरणान् प्राहिनोतृणराजसु फलप्रकरसङ्कीर्णं दैत्यदेहैर्कधासुभिः रराजभूस्तथालाग्रैः गणैरिव नभस्थलं तयोस्तत्सु महत्कर्म निशाम्य विबुधादयः मुमुचुः पुष्पवर्षाणि चक्रोर्वाद्यानि तुष्टुवुः अतत्तालफलान्याधन् मनुष्या गतसाध्वसाः तृणं च पशवश्चेरुः हतधेनुककानने कृष्णः कमलपत्राक्षः पुण्यश्रवणकीर्तनः स्तूयमानोऽनुगैर्गोपैः साग्रजो व्रजमाव्रजते तं गोरजश्चुरितकुन्तलबद्धभर्ग वन्यप्रसूनरुचिरेक्षणचारुहासं वेणुं क्वनन्तमनुगैरनुगीतकीर्तिं
गोप्यो दिदृक्षिददृशोऽभ्यगमन् समेताः पीत्वा मुकुन्दमुखसारघमक्षिभृङ्गैः तापं जगुर्विरगजं व्रजयोषितो हि तत्सत्कृतिं समधिगम्य विवेशगोष्ठं सौरीडहासविनयं यदपाङ्गमोक्षं तयोर्यशोधारोहिण्यो पुत्रयोः पुत्रवत्सले यथा कामं यथा कालं व्यधत्तां परमाशिषः गताध्वानश्रमौ तत्र मज्जनोन्मर्दनादिभिः नीवीं वसित्वा रुचिरां दिव्यसृग्गन्धमण्डितौ जनन्युपहृतं प्राश्य स्वाद्वन्नमुपलालितौ संविश्य वरशय्यायां सुखं सुषुपतुर्व्रजे एवं स भगवान् कृष्णो बृन्दावनचरः क्वचित् ययौ रामं ऋते राजन् काळिन्दीं सखिभिर्वृतः अथ गावश्च गोपाश्च निदाघातपपीडिताः दुष्टं जलं पपुस्तस्याः तृषार्ता विषुदूषितं विषाम्बस्तदुपस्पृश्य दैवोपहतचेतसः निपेतुर्व्यसवः सर्वे सलिलान्ते कुरुद्वः वीक्ष्य तान् वै तथा भूतान् कृष्णो योगेश्वरेश्वरः ईक्षयामृतवर्षिण्या स्वनातान् समजीवयत् ते सम्प्रतीतस्मृतयः समुत्थाय जलान्तिकात् आसन् सुविस्मिता सर्वे वीक्षमाणाः परस्परम् अन्वमं सततद्राजन् गोविन्दानुग्रहेक्षितं पीत्वा विषं परेतस्य पुनरुत्थानमात्मनः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे धेनुकवधो नाम पञ्चदशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीगुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ षोडशोऽध्यायः। श्रीशुक उवाच विलोक्य दूषितां कृष्णां कृष्णः कृष्णा हि न विभुः तस्या विशुद्धिमन्विच्छन् सर्पं तम् उदवासयत्। राजोवाच कथमन्तर्जले गाधे न्यगृह्णाद् भगवान् महिं स वै बहुयुगावासं यथासीद् विप्रकथ्यतां ब्रह्मन् भगवतस्तस्य भूम्नः स्वच्छन्दवर्तिनः गोपालोद्धारचरितं कस्तृप्येतामृतं जुषन्। श्रीशुक उवाच कालिन्द्यां कालीयस्यासीद् हृदः कश्चिद् विषाग्निना श्रप्यमानपया यस्मिन् पतन्त्युपरि खगाः विपृष्मता विशोधोर्मि मारुतेनाभिमर्शिताः म्रियन्ते तीरगायस्य प्राणिनस्थिरजङ्गमाः तं चण्डवेगविषवीर्यमवेक्ष्य तेन दुष्टां नदीं च कलसंयमनावतारः कृष्णः कदम्बमतिरुह्य ततो अतितुङ्गम् आस्फोट्य गाढरशनोऽन्यपतद्विशोध्ये सर्पहृदः पुरुषसारनिपादवेग संक्षोभितोरगविशोच्व सिताम्बुराशिः पर्यक्लिप्तो विषकषाय विभीषणोर्मिः धावन् धनुःशतमनन्तबलस्य किं तत्
तस्य हृदे विहरतो भुजदण्डगूर्ण वार्गोषमङ्गवरवारणविक्रमस्य आश्रुत्य तत्स्वसधनाभिभवं निरीक्ष्य चक्षुश्रवा समसरत्तधमृष्यमानः तं प्रेक्षणीयसुकुमारगणावधातं श्रीवत्सपीतवसनं स्मितसुन्दरास्यं क्रीडन्तमप्रतिभयं कमलोदराङ्घ्रिं सन्दर्श्यमर्मसुरुषा भुजया चचाद तं नागभोगपरिवीतमदृष्टचेष्टम् आलोक्य तत्प्रियसखाः पशुपाभृशार्ताः कृष्णे अर्पितात्मसुहृदर्थकलत्रकामा दुःखानुशोकभयमूढधियो निपेतुः गावो वृषा वत्सतर्यः क्रन्धमानासु दुःखिताः कृष्णे न्यस्तीक्षणा भीता रुद्धत्य इव तस्तिरे अत व्रजे महोत्पाताः त्रिविधा हि यति दारुणाः उत्पेतुर्भुवि दिव्यात्मनि आसन्नाभयशंसिनः तानालक्ष्य भयोद्विग्ना गोपानन्दपुरोगमाः विना रामेण गाः कृष्णं ज्ञात्वा चारयितुं गतं तैर्धुर्निमित्तैर्निधनं मत्वा प्राप्तमदद्वितः तत्प्राणास्तन्मनस्कास्ते दुःखशोकभयातुराः आबालवृद्धवनिताः सर्वेङ्गपशुवृत्तयः निर्जग्मुर्गोकुलादीनाः कृष्णदर्शनलालसाः तांस्तथा कातरान् वीक्ष्य भगवान् माधवो बलः प्रहस्य किञ्चिन्नोवाच प्रभावज्ञो अनुजस्य सह तेन्वेषमानादयितं कृष्णं सूचितया पदैः भगवद्लक्षणैर्जग्मुः पदव्या यमुनातटं ते तत्र तत्राब्जयवाङ्कुशाशनी ध्वजोपपन्नानि पदानि विष्पतेः मार्गे गवामन्यपदान्तरान्तरे निरीक्षमाणाय युरङ्गसत्वराः अन्तर्हृदे भुजगभोगपरीतमारात् कृष्णं निरीहम् उपलभ्य जलाशयान्ते गोपांश्च मूढधिषणान् परितः पशुंश्च सङ्क्रन्दतः परमकश्मलमापुरार्ताः गोप्यो अनुरक्तमनसो भगवत्यनन्ते तत्सौहृदस्मितविलोकगिरस्मरन्त्यः ग्रस्ते हि न प्रियतमे वृषदुःखतप्ताः शून्यं प्रियव्यतिहृतं ददृशुस्त्रिलोकम् ताः कृष्णमातरमपत्न्यमनुप्रविष्टां तुल्यव्यता समनुगृह्य शुचस्रवन्त्यः तास्ताव्रजप्रियकथाः कथयन्त्यासन् कृष्णाननेर्पितदृशो मृतकप्रतीकाः कृष्णप्राणान् निर्विशतो नन्दाधीन् वीक्ष्य तं ह्रदं प्रत्यषेधत्स भगवान् रामः कृष्णानुभाववित् इत्थं स्वगोकुलमनन्यगतिं निरीक्ष्य सस्त्रीकुमारमतिदुःखितमात्महेतोः आज्ञाय मर्त्यपदवीम् अनुवर्तमानः स्थित्वा मुहूर्तमुदतिष्ठतुरङ्गबन्धात् तत्प्रत्यमानवपुषा व्यतितात्मभोगः त्यक्त्वोन्नमय्य कुपितस्वपनान् भुजङ्गः तस्थोश्वसन् श्वसनरन्ध्रविशाम्बरीश
स्तब्धीक्षणोल्मुखमुखो हरिमीक्षमाणः तं जिह्वया द्विषिकया परिलेलिहानं द्वे सृक्किनीह्यति करालविषाग्निदृष्टिं क्रीडन्नमुं परिससार यथा खगेन्द्रो बभ्रामसोऽप्यवसरं प्रसमीक्षमाणः एवं परिभ्रमहतोजसमुन्नतांसम् आनम्य तत्पृतुशिरस्वधिरूढ आद्यः तन्मूर्धरत्ननिकरस्पर्शातिताम्र पादाम्बुजो अखिलकलादिगुरुर्ननर्त तं नर्तुमुद्यमतवेक्ष्य तथा तदीय गन्धर्वसिद्धसुरचारणदेववद्वग प्रीत्या मृदङ्गपनवानकवाद्यगीत पुष्पोपहारनुतभिः सहसोपसेदुः यद्यच्चिरो न नमतेङ्गशतैकशीर्ष्णग तत्तन्ममर्दकरदण्डतरोङ्घ्रिपातैः क्षीणायुषो भ्रमत उल्बणमास्यतोऽसृङ् नस्तु वमन् परमकश्मलमापनागः तस्याक्षिभिर्गरलमुद्वमतः शिरस्सु यद्यत् समुन्नमति निःश्वसतो रुषोच्चैः नृत्यन् पदानुनमयन् दमयां बभूव पुष्पैः प्रपूजितयिवेह पुमान् पुराणः तच्चित्रताण्डवविरुग्णपनातपत्रो रक्तं मुखैर्वुरुवमन् नृपभग्नगात्रः स्मृत्वा चराचरगुरुं पुरुषं पुराणं नारायणं तमरणं मनसा जगाम कृष्णस्य गर्भजगतोऽतिभरावसन्नं पार्ष्णीप्रहारपरिरुग्णपनातपत्रं दृष्ट्वा हि माध्यमुपसेदुरमुष्य पत्न्यः आर्ताश्लथत्वसनभूषणकेशबन्धाः तास्तं सुविघ्नमनसोत पुरस्कृतार्भागा कायं निधाय भुवि भूतपतिं प्रणीमुः साध्व्यकृताञ्जलिपुटा शमलस्य भर्तुः मोक्षेप्सवः शरणदं शरणं प्रपन्नाः नागपत्न्याऊचुः न्यायो हि दण्डकृतकिल्बिषेऽस्मिन् तवावतारः कलनिग्रहाय रिपोसुतानामपि तुल्यदृष्टेः दत्सीधमं फलं एवानुशंसन् अनुग्रहोऽयं भवतः कृतो हि नो दण्डोऽसतां ते खलु कल्मषापः यद्दन्दशूकत्वममुष्य देहिनः क्रोधोऽपि ध्यानुग्रह एव सम्मतः तपस्सु तप्तं किमनेन पूर्वं निरस्तमानेन च मानधेन धर्मोऽथवा सर्वजनानुकम्पया यतो भवान् स्तुष्यति सर्वजीवः कस्यानुभावोऽस्य न देव विद्महे तवाङ्घ्रिरेणुस्पर्शाधिकारः यद्माञ्छया श्रीर्ललनाचरत्तपो विहाय कामान् सुचिरं धृतव्रता न नाकपृष्ठं न च सार्वभौमं न पारमेष्ट्यं न रसाधिपत्यं न योगसिद्धिरपुनर्भवं वा वाञ्छन्ति यत्पादरजः प्रपन्नाः तदेशनातापदुरापमन्यैः तमोजनिः क्रोधवशोऽप्यहीशः संसारचक्रे भ्रमतः शरीरिणो यदिच्छत स्याद्विभवः समक्षः नमस्तुभ्यं भगवते पुरुषाय महात्मने भूतावासाय भूताय पराय परमात्मने ज्ञानविज्ञाननिधये ब्रह्मणे अनन्तशक्तये अगुणाय विकाराय नमस्ते प्राकृताय च
कालाय कालनाभाय कालावयवसाक्षिणे विश्वाय तद्वुपद्रष्ट्रे तत्कर्त्रे विश्वहेतवे भूतमात्रेन्द्रियप्राण मनोबुद्ध्याशयात्मने त्रिगुणेनाभिमानेन गूढस्वात्मानुभूतये नमो अनन्ताय सूक्ष्माय कूटस्थाय विपश्चिते नानावादानुरोधाय वाच्यवाचकशक्तये नमः प्रमाणमूलाय कवये शास्त्रयोनये प्रवृत्ताय निवृत्ताय निगमाय नमो नमः नमः कृष्णाय रामाय वसुदेवसुताय च प्रद्युम्नाय निरुद्धाय सात्वतां पतये नमः नमो गुणप्रदीपाय गुणात्मच्छादनाय च गुणवृत्युपलक्ष्याय गुणद्रष्ट्रे स्वसंविधे अव्याकृतविहाराय सर्वव्याकृतसिद्धये ऋषिकेश नमस्तेस्तु मुनये मौनशीलिने परावरगतिज्ञाय सर्वाध्यक्षाय ते नमः अविश्वाय च विश्वाय तद्द्रष्ट्रेस्य च हेतवे त्वं ह्यस्य जन्मस्थिति संयमान् प्रभो गुणैरनीहो कृतकालशक्तिदृक् तत्तत्स्वभावान् प्रतिबोधयन् सतः समीक्षयामोघविहारयीहसे तस्यैव ते मोस्तनवस्त्रिलोक्यां शान्ता शान्ता उत मूढयोनयः शान्ताः परीयास्ते यदुनावितुं सतां स्थातुश्च ते धर्मपरीप्सये हतः अपराधः सकृद्भर्त्रा सोढव्यस्वप्रजाकृतः क्षन्तुमर्हसि शान्तात्मन् मूढस्य त्वामजानतः अनुगृह्णीष्व भगवन् प्राणान् त्यजति पन्नगः स्त्रीणां न साधुशोच्यानां पतिः प्राणः प्रधीयतां विधेयिते किङ्करीणाम् अनुष्ठेयं तवाज्ञया यच्छ्रद्धयानुतिष्ठन् वै मुच्यते सर्वतो भयात् श्रीशुक उवाच इत्थं स नागपत्नीभिः भगवान् समभिष्टुतः मूर्छितं भग्नशिरसं विससर्जाङ्घ्रिकुट्टनैः प्रतिलब्धेन्द्रियप्राणः कालीयशनकैर्हरिं कृच्छ्रात् समुच्छ्वसन्धीनः कृष्णं प्राह कृताञ्जलिः काल्य उवाच वयं कलासहोत्पत्त्या तामसा दीर्घमन्वयः स्वभावोद्धुस्त्यजो नाथ लोकानां यदसद्ग्रहः त्वया सृष्टम् इदं विश्वं दातर्गुणविसर्जनं नानास्वभाववीर्यौजो योनिबीजाशयाकृति वयं च तत्र भगवन् सर्पाजात्युर्मन्यवः कथं त्यजामस्त्वन्मायां दुस्त्यजां मोहिता स्वयं भवान् हि कारणं तत्र सर्वज्ञो जगदीश्वरः अनुग्रहं निग्रहं वा मन्यसि तद्विदेहिनः श्रीशुक उवाच इत्याकर्ण्यवचः प्राह भगवान् कार्यमानुषः नात्र स्तेयं त्वया सर्प समुद्रं याहि माचिरं स्वज्ञात्यपत्यधाराढ्यो गोनृभिर्भुज्यतां नदी ययेतत् संस्मरेन्मर्त्यः तुभ्यं मदनुशासनं कीर्तयन् उभयो सन्ध्योः न युष्मद्भयमाप्नुयात् योऽस्मिन् स्नात्वा मदा क्रीडे देवादींस्तर्पयेज्जलैः उपोष्य मां स्मरन्नर्चेत् सर्वपापैः प्रमुच्यते द्वीपं रमणकं हित्वा रदमीतम् उपाश्रितः यद्भयात् स सुपर्णस्त्वां
नाध्यान्मत्पादलाञ्छितं श्रीशुक उवाच एवमुक्तो भगवता कृष्णेनाद्भुतकर्मणा तं पूजयामास मुधा नागपत्न्यश्च सादरं दिव्याम्बरशृङ्मणिभिः प्रार्थ्यैरपि भूषणैः दिव्यगन्धानुलेपैश्च महत्योत्पलमालया पूजयित्वा जगन्नाथं प्रसाद्य गरुडध्वजं ततः प्रीतोऽभ्यनुज्ञातः परिक्रम्याभिवन्द्यतं सकलत्र सुहृत्पुत्रो द्वीपमब्धेर्जगामः तदैव सामृतजला यमुना निर्विषाभवत् अनुग्रहाद् भगवतः क्रीडामानुषरूपिणः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे काळीयमोक्षणं नाम षोडशोऽध्यायः। अथ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा।